अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य भुवनेश्वरे 18 प्रवासी भारतीय दिवस सम्मेलनस्य कुर्यात् उद्घाटनं। प्रवासी भारतीय एक्सप्रेस इत्येतत् रेलयानं हरितध्वजां प्रदर्शयेत् असौ। 50 अधिकेभ्यः देशेभ्यः 5,000 प्रतिनिधयः सहभागितायै सन्ति आगताः। तिरुपतिमन्दिरे जाते अतिसम्मर्दे षण्णां जनानां मृत्युः, प्रायः 40 व्रणिताः सन्ति। मुख्यमन्त्रिणः निर्देशे रात्रौ एव तत्र प्राप्तवन्तः अनेके मन्त्रिणः। प्रधानमन्त्रिणा अपि दुर्घटनायां प्रकटितं दुःखम्। व्रणितान् अद्य सम्मिलेत् चन्द्रबाबू नायडू इत्येषः। मुख्यमंत्री योगी आदित्यनाथः प्रयागराजे अद्य कुर्यात् महाकुम्भसज्जतानां निरीक्षणं। षण्णां नूतनानां कॉरिडोर इति वीथीनां कुर्यात् उद्घाटनं। साधुवृन्दानां पदाधिकारिणः अपि सम्मिलेत् असौ। लॉस एंजेलिस इत्यत्र अरण्ये दुरापन्नेन अग्निकाण्डेन चिन्ताकुला स्थितिः। 5 जनानां मृत्युः, सहस्रशः आवासाः ज्वलिताः, प्रायः 1,00,000 जनाः परित्राताः। राष्ट्रपतिः बाइडेन् इत्येषः प्रदत्तवान् सर्वसम्भवसहायतार्थम् आश्वासनम्। खो-खो इति खेलविश्वचषकप्रतियोगितायै दलस्य घोषणा अद्य। जनवरी मासस्य 13 दिनाङ्कतः दिल्ल्यां समारप्स्यन्ते स्पर्धाः। भारत-नेपाल मध्ये आयोजिष्यमाणेन खेलक्रमेण भविष्यति विश्वचषकप्रतियोगितायाः शुभारम्भः। प्रधानमंत्री नरेन्द्र मोदी अद्य ओडिशा राज्यस्य भुवनेश्वरे 18 प्रवासी भारतीय दिवस सम्मेलनस्य औपचारिकम् उद्घाटनं कुर्यात्। एतदतिरिच्य प्रधानमंत्री प्रवासी भारतीय एक्सप्रेस इत्येतस्य रेलयानस्य उद्घाटनयात्रार्थं हरितध्वजाम् अपि प्रदर्शयेत्। प्रवासी भारतीयेभ्यः एतत् विशेषपर्यटकरेलयानं भवेत्। रेलयानमिदं निजामुद्दीन रेलस्थानकात् प्रस्थाय 3 सप्ताहावधौ पर्यटनदृशा, धार्मिकदृशा च महत्वपूर्णानि स्थलानि गच्छेत्। अपरत्र रामायणरिक्थं प्रविधिक्षेत्रे विकसितभारते च प्रवासिनां योगदानं, माण्डवीतः मस्कट् यावत् भारतीयप्रवासिनां विकासः, अथ ओडिशाराज्यस्य रिक्थं संस्कृतिः च इत्येतासां चतस्रीणां प्रदर्शनीनाम् अपि उद्घाटनं प्रधानमन्त्री मोदी कुर्यात्। त्रिनिदाद अथ टोबैगो इत्येतस्य गणराज्यस्य राष्ट्रपतिः क्रिस्टीन् कार्ला कंगालू इत्येषा सम्मेलनस्य अस्य मुख्या अतिथिः अस्ति। असौ दृश्यश्रव्यमाध्यमेन सम्मेलनं सम्बोधयेत्। एतस्मिन् सम्मेलने 50 देशेभ्यः 5,000 प्रतिनिधयः सम्मिलिताः स्युः इति अवधेयम्। आन्ध्रप्रदेशस्थिते तिरुमाला तिरुपति देवस्थानम् इत्यस्मिन् मन्दिरे गतसायम् अर्थात् बुधवासरे जनसम्मर्दः दुरापादितं गतः। सहसा दुरापन्नायाम् एतस्यां जनसम्मर्ददुर्घटनायां षण्णां श्रद्धालूनां निधनं जातम्। 40 च श्रद्धालवः तत्र व्रणिताः जाताः। व्रणितानां तिरुपतिस्थिते श्री वेङ्कटेश्वर रामनारायण रुय्या इति प्राशासनिके चिकित्सालये उपचारः प्रचलति। ध्येयं यत् वैकुण्ठद्वारं 10 दिनानि यावत् दर्शनार्थं समुद्घाटितमस्ति। अतः मन्दिरस्य वैकुण्ठद्वारदर्शनचिटिकां प्राप्तुं प्रभूतसंख्यायां चिटिकास्वीकृतिस्थले जनसम्मर्दः जातः। तत्रैव अव्यवस्थाकारणेन एषा दुर्घटना अजायत। आन्ध्रप्रदेशस्य तिरुमाला तिरुपति देवस्थानम् इति मन्दिरे जातां जनसम्मर्ददुर्घटनाम् आलक्ष्य प्रधानमन्त्री नरेन्द्र मोदी अपि दुःखं प्रकटितवान्। प्रधानमन्त्री कार्यालयपक्षतः सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितं गतं यत् आन्ध्रप्रदेशस्य तिरुपतिस्थले जातां दुर्घटनां श्रुत्वा दुःखितः अस्मि। मदीयाः शोकसन्तप्तिः तैः परिवारैः समं सन्ति येषां प्रियजनानां निधनम् अभवत्।
अहं प्रार्थये यत् व्रणिताः जनाः शीघ्रमेव स्वास्थ्यलाभं प्राप्नुवन्तु। आन्ध्रप्रदेशप्रशासनं दुष्प्रभावितेभ्यः सर्वसम्भवसहायतां प्रददाति। तत्रैव तिरुपतिमन्दिरदुर्घटनायाम् आन्ध्रप्रदेशस्य मुख्यमन्त्री एन् चन्द्रबाबू नायडू इत्येषः अपि दुःखं प्रकटितवान्। असौ दृश्यश्रव्यतन्त्रमाध्यमेन स्थितिं निरीक्षितवान्। अथ सामाजिके सञ्जालपटले एक्स् इत्यत्र लिखितवान् यत् तिरुपतिमन्दिरस्य तिरुमाला श्रीवारीति वैकुण्ठद्वारं निकषा दर्शनार्थं विष्णुनिवासम् इति अनुमतिपत्रस्वीकृतिस्थले सञ्जातायां जनसम्मर्ददुर्घटनायां भक्तानां मृत्युं श्रुत्वा स्तब्धः अस्मि। एषा दुर्घटना तदा सञ्जाता यदा भक्तानां प्रभूतसङ्ख्या चिटिकां प्राप्तुं तत्र एकत्रीभूता आसीत्। अहम् उच्चाधिकारिणः निर्दिष्टवान् यत् ते दुर्घटनास्थलं प्राप्य आवश्यकं कार्याचरणं कुर्वन्तु, येन व्रणिताः यथा आवश्यकं चिकित्सोपचारं प्राप्नुवन्तु। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य मेघालयस्य उमयं स्थितस्य ICAR इत्येतस्य भारतीय कृषि अनुसंधान परिषदः स्वर्णजयन्ती कार्यक्रमस्य उद्घाटनं कुर्यात्। एतस्मिन् कार्यक्रमे केन्द्रीय कृषि कृषक कल्याण ग्रामीण विकास मन्त्री शिवराज सिंह चौहानः अपि उपस्थितः भवेत्। एतदतिरिच्य राष्ट्रपतिः तत्र किसान एक्सपो इत्येतस्य मेलकस्य अपि उद्घाटनं कुर्यात्। अत्रान्तरे राष्ट्रपतिवर्या कृषकैः अथ स्वयं सहायता समूह सदस्यैः समं संवादमपि कुर्यात्। एकः देशः एकं निर्वाचनम् इत्यनेन सम्बद्धस्य संसदि उपस्थापितं गतस्य 29-तमस्य संविधान संशोधन विधेयकस्य समीक्षायै निर्मितायाः संयुक्तसंसदीयसमितेः प्रथमा मन्त्रणा गतदिने समाचरितं गता। PP चौधरी इत्येतस्य अध्यक्षतायां संघटिते 39 सदस्यात्मके एतस्मिन् उपवेशने विभिन्नानां राजनीतिकदलानां सांसदाः सहभागितां समाचरितवन्तः। मन्त्रणायाः प्रथमे दिने एकः देशः एकं निर्वाचनम् इत्यनेन सम्बद्धस्य विधेयकस्य प्रावधाने समितेः सदस्यानां समक्षं समुपस्थापितं गतानि। सममेव एतस्मिन् उपवेशने प्रावधानैः सम्बद्धेषु विभिन्नेषु प्रकरणेषु चर्चा अपि आचरिता। अथ विधेयकस्य समर्थने एतस्य आवश्यकता विषयाः अपि समितेः समक्षं समुपस्थापितं गताः। केन्द्रीय स्वास्थ्य मंत्री JP नड्डा असम राज्यस्य मुख्यमन्त्रिणा हिमन्ता बिस्वा शर्मा इत्यनेन सह गुवाहाटी स्थितम् एम्स इति अखिल भारतीय आयुर्विज्ञान संस्थानं निरीक्षितवान्। स्वास्थ्यमन्त्री तत्र संस्थान परिसरे एकं पादपमपि आरोपितवान् अथ संस्थानस्य विकासकार्याणि समीक्षितवान्। केन्द्रीय स्वास्थ्यमन्त्री संस्थानस्य कार्यकारी निदेशकेन डॉक्टर अशोक पौराणिकेन सह उपवेशनमपि कृतवान्, यत्र अन्ये वरिष्ठसदस्याः अपि उपस्थिताः आसन्। फैकल्टी और यहाँ की OPD पर बहुत तीव्र गति से काम हो रहा है और IPD भी बहुत जल्दी हम इसको और स्ट्रेंथन करेंगे। फैकल्टी के दृष्टि से भी एनहांसमेंट करने का काम चल रहा है। We have reviewed the situation. I am satisfied and few directions have been given so that the bottlenecks are removed in due course of time, and by mid of 2025. ओडिशा राज्यस्य भुवनेश्वर नगरे गतदिने युव प्रवासी भारतीय दिवस कार्यक्रमः आयोजितं गतः। एतस्य कार्यक्रमस्य शुभारम्भं विदेशमन्त्री डॉक्टर S जयशंकरः अथ ओडिशा राज्यस्य मुख्यमन्त्री मोहन चरण मांझी इत्येषः कृतवन्तौ। अत्रावसरे युवखेलप्रकरणानां मन्त्री मनसुख माण्डवियाः अपि उपस्थितः आसीत्। एतेन आयोजनेन सममेव 18 प्रवासी भारतीय दिवस सम्मेलनेन सम्बद्धाः कार्यक्रमाः अपि समारब्धाः। विदेशमन्त्री डॉक्टर S जयशंकरः कार्यक्रमं सम्बोधितवान् अथ असौ उक्तवान् यत् युवानः भारतस्य विकासे महत्त्वपूर्णां भूमिकां निभालयन्ति इति। वार्ताप्रकरणे अधुना महाकुम्भसम्बद्धाः वार्ताः।
उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अद्य प्रयागराजं गच्छेत्। प्रवासावधौ उत्तरप्रदेशस्य मुख्यमंत्री सर्वेषाम् अखाड़ा इति साधुवृन्दानां पदाधिकारिणः सम्मिलेत्। अथ महाकुम्भमालक्ष्य विविधसज्जताः अपि अधिकारिभिः सह समीक्षेत। एतेन सहैव मुख्यमंत्री महाकुम्भसम्बद्धानि कार्याणि अपि निरीक्षेत। योगी आदित्यनाथः प्रयागराजे षण्णां नूतनानां कॉरिडोर इति वीथीनाम् उद्घाटनमपि कुर्यात्। अवधेयं यत् महाकुम्भस्य समारम्भः जनवरी मासस्य 13 दिनाङ्के भविष्यति। 14 च दिनाङ्के प्रथमम् अमृतस्नानं भविष्यति, यत्र श्रद्धालवः अतिमात्रं स्नानार्थं प्राप्स्यन्ति इति। महाकुंभ क्षेत्रे वैष्णव संप्रदायस्य अखिल भारतीय वैष्णव तीनो अनि अखाड़े इत्येतेषां साधुवृन्दानां नगरप्रवेशः जातः। नगरप्रवेशावसरे साधुवृन्दानां शोभायात्रा भव्यतया समायोजितं गता। श्री निर्वाणी अनि अखाड़ा, श्री निर्मोही अनि अखाड़ा, श्री दिगंबर अनि अखाड़ा इत्येतेषां त्रयाणां साधुवृन्दानां 10 सहस्राधिकाः साधवः सन्यासिनः च अत्र समवेताः आसन्। मेडिकल कॉलेज इत्यस्मात् चतुष्पथात् समारब्धा एषा नगरप्रवेशयात्रा 3 किलोमीटर मितं दौर्यम् अवाप्य महाकुम्भक्षेत्रं प्राविशत्। ज्ञातमेव यत् जनवरी मासस्य 13 दिनाङ्कात् सनातनास्थायाः महापर्वणः महाकुम्भस्य समारम्भः भविष्यति। एतस्मिन् पर्वणि सनातनधर्मावलम्बिनः बहवः महाकुम्भस्थलम् आगच्छन्ति। परं केचन तथा भूताः श्रद्धालवः अपि सन्ति ये कतिपयकारणैः महाकुम्भक्षेत्रम् आगन्तुं न प्रभवेयुः। तादृशेभ्यः श्रद्धालुभ्यः पञ्चाग्नि इत्याख्येन साधुवृन्देन एका व्यवस्था कल्पिता अस्ति। विश्रामावस्थितस्य हनुमतः प्रतिमया सह महाकुम्भस्य मृत्तिका अथ तीर्थोदकं तेषां श्रद्धालूनां गृहाणि पर्यन्तं प्रेषयिष्यन्ते, ये अत्र सहभागितां कर्तुं न प्रभवेयुः। एतदर्थं साधुवृन्देन कलशयात्रायाः आयोजनम् अपि कृतम्। ये संगम का जल लेके हम लोग श्री पंचाग्नि अखाड़े में जा रहे हैं। ये जो हमारे यात्री जो विश्व के जो लोग नहीं पहुंच पा रहे हैं कुंभ में, इस महाकुंभ में, उनको ये प्रसाद हम लोग पहुंचाने का प्रयास कर रहे हैं। हम लोग आज कलश यात्रा निकालने का एकमात्र उद्देश्य है कि दुनिया के हर कोने से जो सनातनी यहाँ तक नहीं पहुंच पा रहे हैं उन तक, और जो आ रहे हैं उन तक एक मेमोरी याददाश्त कुंभ की जाए। इसलिए भगवान लेटे हुए हनुमान जी, बजरंगबली हनुमान जी की अद्वितीय प्रतिमा और पवित्र संगम का जल, और देखे हैं जैसे देखे संगम की पवित्र मिट्टी को अभिमंत्रित करके ऐसे बॉक्स में रख करके उन तक हम पहुंचाने की कोशिश कर रहे हैं। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।